अतिमुत्तमाञ्जहाति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अदोऽयं वै पूर्णाहुतिः अस्यामेव यजतिष्ठति स्वाहा अग्नये सप्तपदय इदं नमः विघ्नेश्वराय नमः पूर्णादिमुहूर्तस्मुहूर्तस्तु एतत्समुहूर्तकाले सूर्यादीनां नवानां ग्रहाणामत्यन्त आनुकूल्यता फलसिद्धिरस्तु ओं शन्तमे मयत्तमे परिन्तमे अनुकामत्तमे कामत्तमे सोमरदत्तमे भद्रन्तमे जयत्तमे वस्यत्तमे सत्तमे भगत्तमे द्रवणन्तमेन्द्रातमे दत्तातमे क्षेमत्तमे हृदित्तमे विस्पन्तमे महत्तमे संवित्तमे ज्ञात्रन्तमे सूक्तमे वसोस्तमे चीरन्तमे लयत्तमे मृदन्तमे अमृदन्तमे एक्ष्पन्तमे नाभयत्तमे जीवादत्तमे दीर्घायत्पन्तमे अनमित्रन्तमे अभयन्तमे सुगन्तमे चैनन्तमे शोषातमे शिथिलन्तमे सुमुहूर्तकाले सूर्यादीनां नवानां ग्रहाणामत्यन्त आनुकूल्यता फलसिद्धिः